केचन जनाः एतादृशाः भवन्तः तान् वयं हृदयात् विस्मृतुं न शक्नुमः। तस्य जीवनं केवलम् एकम् उदाहरणम् एव नास्ति, अपि तु मानवस्य कृते आशीषम् अपि अस्ति। साधु भूत्वा संसारं त्यक्त्वा तु मानव सेवा करणीयं तु सरलम् अस्ति, किन्तु उद्योगपतिः भूत्वा सिद्धान्त पालन कुर्वन् स्वजीवनं मानव सेवां कृतवान् तादृशः पुरुषः अस्ति रतन टाटा वर्यः। आगच्छन्तु दर्शकाः, अद्य वयं पश्यामः रतन टाटा महोदयस्य जीवनस्य उपरि आधारितं नाटकम्। चित्रगुप्त, इदानीं किमर्थं विलम्बः भवति? रतन टाटा वर्यस्य स्वर्गागमनं कदा भविष्यति? इंद्रदेव, अहं रतन टाटा महोदयस्य स्थितिविवरणं करिष्यामि। स्थितिविवरणम्? इंद्रदेव, कार्मिकस्थित्याः विवरणं दृष्ट्वा एव अहं ज्ञातुं शक्नोमि यत् तं देवलोकस्य कस्मिन् स्तरे प्रेषयामि। अहं मन्ये यमराजस्य महिषाणाम् इन्धनं न प्राप्यते, अतः विलम्बः भवति। इंद्रदेव, इन्धनस्य आवश्यकता आङ्ग्लब्राण्डस्य बफेलो इत्यस्य भवति। मम पौण्ड्रक महिषस्य जन्म तु शिवस्य रौद्रस्वरूपः जङ्गातः भवति। सः दृढरूपः शक्तिस्वरूपः मृत्युसूचकः अस्ति। किन्तु इंद्रदेव, रतन टाटा वर्यस्य कृते एतदर्थं दिव्यैस्तारस्य विमानस्य आवश्यकता वर्तते। अवश्यं प्रेषयिष्यामि। मम प्रिय पुष्पक विमानं प्रेषयामि, परन्तु एकस्य प्रश्नस्य उत्तरम् इच्छामि। कीदृशः प्रश्नः इंद्रदेव? जैगुआर फोर्ड इति आङ्ग्ल ब्राण्ड् क्रयणस्य टाटा वर्यस्य क्षमता आसीत्, तथापि नैनो इत्येतत् लघुयानं किमर्थं निर्मितम्? शृणोतु इंद्रदेव, रतन टाटा द्वारा निर्मितः प्रथम कार्यानं टाटा इंडिका असफला जाता। तथा च रतन टाटा वर्य फोर्ड उद्योगस्य अध्यक्षं प्रति सहकारिताया कृते गतवान्। बिल फोर्ड उक्तवान् यत् भारतस्य समीपे कार्यानं निर्माणस्य कृते अनुभवं नास्ति। फोर्ड अमेरिका अवश्य टाटा इंडिकां कार्यानं क्रयित्वा भारतम् अनुग्रहिष्यति। अनुग्रहति? अपमान, घोर अपमान। एतत्तु न केवलं रतन टाटा महोदयस्य, अपि तु भारतस्य एव अपमानम् आसीत्। शान्तं भवतु अग्निदेव, शान्तम्। एतद् अपमानमपि रतन टाटा वर्यः स्वशक्तिरूपेण परिवर्तितवान्, तथा च इंडिकां भारतस्य सफलतमं कार्यानं कृतवान्। अद्य भारत कार्यानस्य उद्योगे टाटा समूहस्य 16 कार्यानानि सन्ति। चित्रगुप्त, किन्तु टाटा नैनो किमर्थं निर्मितवान्? टाटा नैनो इति कार्यानं रतन टाटा वर्यः भावुकः भूत्वा इंद्रदेव नैनो इत्यस्य प्रक्षेपणस्य अवसरे रतन टाटा वर्यः किम् उक्तम् इति शृणोतु। तस्मिन् दिने प्रचण्ड वृष्टिः भवति स्म। मम यानस्य दक्षिणे एकः युवकः स्वपत्न्या बालकद्वयेन च सह स्कूटर यानस्य उपरि उपविष्टः आसीत्। मम हृदयं द्रवितं भवति स्म। यदि स्कूटर यानं स्खलेत् तर्हि किं वा भवेत्? किञ्चित् कालानन्तरम् इव मम भयं वास्तविकतां प्राप्तवान्। तस्मिन् दिने अहं सङ्कल्पित कृतवान् यत् वयं सामान्यजनस्य कृते सुरक्षितानि अल्पलाभयुक्तानि मितव्ययी च वाहनानि निर्माणं करिष्यामः। केवलम् 1 लक्ष रूप्यकेभिः वयं जनसामान्यस्य स्वप्नम् आवश्यकता च पूर्णं कर्तुं शक्नुमः। वायुदेव, वयं किमर्थं न चिन्तयामः? तीव्रवायुप्रवाहनेन अनेकानि गृहाणि ध्वस्तानि जातानि। यदा अतीव वृष्टिः भवति तदा किं भवेत् एतस्य चिन्तनम् एव न कुर्मः। सत्यमस्ति अग्निदेव। अद्यत्वे लॉस एंजलिस इत्यस्य आङ्ग्लदेशस्य वनाग्निः कति वेगेन प्रचरति।
तथा च न केवल मानवस्य हानि करोति अपितु प्रकृत्याम् अपि विध्वंस करोति किमर्थं पृथ्वी स्वनाशवृत्तुं न समर्था। धूम्रकारणतः कदाचित् आकाशः अपि सन्देशं प्राप्तवान्, किन्तु सः किं कर्तुं शक्नोति? सत्य तु एव अस्ति यत् देवेभ्यः दुःखानुभवं न भवति। यदि वयं दुःखम् अनुभवामः तर्हि किमर्थं निजस्वभावे तिष्ठामः। संवेदनशीलता मनुष्यस्य एव गुणः अस्ति। एतस्य गुणस्य उपार्जनं तु केवलं दुःखानुभवेन भवति। किन्तु इंद्रदेव रतन टाटा वर्य संवेदनशील कथं न भवेत्? 6 मासापर्यंत सेवानंतर सः स्वमातरं कर्करोगात् बहिः आनेतुं न शक्तवान्। यः मानवः मातुः पितुः च वात्सल्यं कदापि समकाले न प्राप्तवान्, यः मानवः श्रमिकः इव लोह उत्पादन केन्द्रे परिश्रमं कृतवान्, सः संवेदनशील कथं न भवेत्? सत्यमस्ति चित्रगुप्त, मानवेषु मनुष्यगुणेन सह देवगुणाः असुरगुणाः च बीजरूपेण सन्ति। कं गुणं भवान् सिञ्चति, एतस्य चिन्तनस्य आवश्यकता अस्ति। मानवः दानव गुणानां प्रभावे कां हानिं कर्तुं समर्थः एतत् द्रष्टुम् अहं भवन्तः ताज होटेल मुम्बै नगरे नेतुम् इच्छामि। पश्यन्तु, 10 आतङ्किजनाः ताज होटेल ओबेराय च उपाहारगृहे आक्रमणं कृतवन्तः। आनंद, मम मुखे शब्दाः न सन्ति। अहं कदापि न चिन्तितवती यत् मम स्वप्नः पूर्ण भवेत्। आनंद, आवयोः विवाहस्य वार्षिकोत्सवः ताज होटल भवने। आनंद, किन्तु आनंद, किन्तु किन्तु परन्तु मा करोतु प्रिये, केवल आनन्दस्य अनुभवं करोतु। आनंद, भवतः टेलिस्कोपस्य किम् अभवत्? भवान् तु दूरदर्शयन्त्रं क्रेतुं धनसञ्चयं कृतवान् आसीत्। प्रिये, भवती एव मम प्रकाशः अस्ति। अहं किमर्थं कोटिकोशं दूरं यावत् स्थितान् तारकान् पश्यामि? यदा भवती मन्दरूपेण हसति तदा भवती प्रकाशितान् तारकान् इव भासते। अभिनन्दनम् अभिनन्दनम्। रीता शर्मा आनंद शर्मा इत्यनयोः युगलस्य बहु बहु स्वागतम्। अभिनन्दनं च अस्मिन् ताज होटेले। भवतोः कृते अद्यतनं दिनं सम्पूर्णजीवनपर्यन्तं स्मरणशीलं भविष्यति। ताज परिवारः भवतोः अनुभवम् इतोपि आनन्दयुक्तं स्मरणशीलं च करिष्यति। धन्यवाद डेनिस महोदय। इदानीं पर्यन्तं तु मम चिन्तनात् मम अनुभवः महत् अस्ति। धन्यवाद डेनिस महोदयः। भवतः अतिथि सत्कारः बहवः अभिनन्दनीयः अस्ति। इदानीम् अहं गृहं गच्छामि। कृपया आज्ञां ददातु। शेट्टी महोदयः भवतोः सेवायां सम्पूर्णरात्रि यावत् उपस्थितः अस्ति। नमस्कार डेनिस महोदय, किम् आवां 5 निमेषस्य कृते मिलितुं शक्नुमः वा? क्षम्यतां शेट्टी महोदय, किन्तु अहं गृहं गन्तुं बाह्यद्वारस्य समीपम् आगतवान्। मम पुत्री अद्य मम प्रतीक्षां करोति, किन्तु अहं दूरवाण्यां वार्तां कर्तुं शक्नोमि। शेट्टी, किम् अभवत्? एषः ध्वनिः कुतः? भवान् कुशलः अस्ति वा? महोदय महोदय, कदाचित् ताजस्य उपरि आक्रमणं भवतु, किन्तु भवान् इति शीघ्रं निर्गच्छतु। शेट्टी महोदय, इदानीं मम अतिथ्यां मम आवश्यकता अस्ति। भवान् मुख्यस्थानं रिक्तं कारयतु। सर्वान् अतिथ्यानां सुरक्षिततया स्वस्वप्रकोष्ठं प्रति गन्तुं मार्गदर्शनं करोतु। महोदय, वयं न जानामि कति आतङ्कवादिनः सन्ति। भवान् सुरक्षितः भवतु। आं महोदय, किन्तु अतिथीनां सुरक्षा एव अस्माकं प्राथमिकता अस्ति। कृपया मुख्यस्थानानां प्रकाशं पिधानं करोतु।
निश्चयेन महोदय। आनंद आनंद प्रिये उत्तिष्ठतु, पश्यतु, प्रिये पश्यतु, भवतीं कृते अहं किम् आनीतवान्। एषा शाटिका भवत्यै बहु रोचते न प्रिये? आनंद प्रिये प्रिये उत्तिष्ठतु, उत्तिष्ठतु, पश्यतु, अस्यां शाटिकायाम् अहं भवतीं द्रष्टुमिच्छामि। प्रिये प्रिये मम कोऽपि मम सहायतां करोतु। प्रिये उत्तिष्ठतु। कट कट चित्रगुप्त महोदय, भवान् भरतमुनेः नाट्यशास्त्रं न पठति वा? नाटकप्रस्तुत्याः समये किमर्थं मृतशरीरं दर्शयति? एषा कथा अथवा नाटकं नास्ति, एतत् तु सत्यचित्रणम् अस्ति। एतस्यां घटनायां तु अनेके जनाः मृतवन्तः आसन्। एतत् मा दर्शयतु चित्रगुप्त। यथा आज्ञापयति देवः, अहं सत्यदर्शनम् एव कारयामि। यदा अग्नि बने प्रज्वलति मार्गे यत् किमपि आगच्छति सर्वान् भस्मं करोति एतस्मिन् स्वरूपे क्रोधाग्नि अस्ति। पूर्वं तु सर्वेषाम् आतंकवादिनां कृते कठोरदण्डः दातव्यम्। वायुदेव, यथा वायुं विना अग्निप्रज्वलनं न भवति, तथैव द्वेष, ईर्ष्या एतयोः प्रतिक्रिया स्वरूपम् एव हिंसा, युद्धम् इत्येतादृशी दानवी प्रवृत्तिः भवति। तर्हि रतनटाटा वर्यः कीदृशां प्रतिक्रियां दत्तवान्? अहम् इदानीं तम् आनेतुं गच्छामि वा चित्रगुप्त? स्पष्टं करोतु। यमदेव, एतादृशी मानवीया प्रतिक्रिया इतिहासं रचितवती। शृणोतु, रतन टाटा वर्य किम् उद्घोषितवान्। टाटा उद्घोषयति यत् ताज होटले ये कर्मचारिणः स्वजीवनं दत्तवन्तः अहं तेषां क्षतिपूर्तिं कर्तुम् असमर्थः अस्मि, किन्तु ये जनाः मृताः तेषां वेतनम् इदानीं तेषां परिवाराय मेलिष्यति। इतोपि तेषां परिवाराणां चिकित्सकीय सुविधा अपि टाटा परिवारः एव दास्यति। तेषां परिवाराणां बालानां शिक्षण व्यवस्थाम् अपि टाटा परिवारः एव करिष्यति। पितरौ इव मार्गदर्शनं कर्तुम् अहम् असमर्थः, किन्तु टाटा प्रत्येक परिवारस्य कृते एकः सचिवः अपि नियुक्तः करिष्यति। ताज होटल भवने या घटना घटिता तस्याः घटनायाः प्रभावः ताजं परितः अपि अभवत्। अतः ये लघु व्यवसायिनः एतस्याः घटनायाः प्रभाविताः जाताः तेषां क्षतिपूर्तिम् अपि टाटा एव करिष्यति। वणिजः तु धनकेन्द्रिताः भवन्ति। भवतः तु लक्ष्यं स्यात् यत् ताज होटेल व्यवसायस्य कथं पुनः शीघ्रातिशीघ्रम् आरम्भं भवेत् इति, किन्तु एतस्य स्थाने भवान् तु परोपकाराय चिन्तयति स्म। भवतः एतादृशेन व्यापारकौशलेन तु टाटा उद्योगः कथं लाभम् एव न स्वीकृतवान् स्यात् इति अहं मन्ये। अहम् इदानीं तम् आनेतुं गच्छामि वा चित्रगुप्त? कृपया स्पष्टं करोतु। किञ्चित् प्रतीक्षां करोतु यमदेव। हे देवराज इंद्र, यदा जे.आर.डी. टाटा रतन टाटा वर्याय उत्तरदायित्वं दत्तवान् तथा जे.आर.डी. टाटा किम् उक्तवान् अहं दर्शयितुम् इच्छामि। एतत् क्षणं मम कृते बहु भावपूर्णम् अस्ति। अहम् एवं चिन्तयामि यत् अहं मम आत्मानं समर्पयन् अस्मि, किन्तु अहं प्रसन्नः अस्मि यतः अहं टाटा संस्थायाः कृते एकम् अप्रतिमं प्रतिभायुक्तं समुचितम् उत्तराधिकारिणं प्राप्तवान्, यः टाटा संस्थायाः मूल्यानां कृते स्वजीवनं समर्पयितुं समर्थः अस्ति, तत्परः अस्ति। रतन टाटा 20 वर्षेभ्यः टाटा उद्योगे कार्यं कुर्वन् अस्ति। एतेषु वर्षेषु सः पूर्णसमर्पणभावेन सम्यक्तया प्रारम्भं कृत्वा प्रबन्धकः पर्यन्तं कार्यं कुर्वन् अस्ति। प्रतिकूलपरिस्थित्यामपि सः सन्तुलितं निर्णयं नीत्वा टाटा संस्थायाः कृते लाभम् अर्जितवान्। तस्य कार्यं दृष्ट्वा अहं पूर्णः आश्वस्तः अस्मि यत् रतन टाटा टाटा समूहस्य ख्यातिम् अग्रे नेतुं समर्थः अस्ति।
तथा च टाटा समूहस्य समुचितम् उत्तरदायित्वं स्वकन्धे ग्रहीतुं समर्थः च। टाटा समूहः समाजे धनलाभस्य अपेक्षया स्वकीयान् सिद्धान्तानां प्राथमिकतां दातुं प्रसिद्धः अस्ति। एतेषां सिद्धान्तानां सिञ्चनं कर्तुं रतन टाटा समर्थः दृश्यते। रतन टाटा टाटा उद्योगं देशहिताय जनकल्याणाय च अग्रे नेतुं गतिशीलः दृश्यते। अहम् आशीषैः तथा च अभिनन्दनेन सह रतनाय एतत् उत्तरदायित्वं ददामि। किन्तु एतत् श्रुत्वा एतत् सिद्धं न भवति यत् सः सफलः उद्योगपतिः अभवत्। इन्द्रदेव एतस्य कृते भारतस्य पत्रकारः रजतशर्मणः उद्घोषणां दर्शयामि। 1991 तमे वर्षे रतन टाटा टाटा समूहस्य उत्तरदायित्वं प्राप्तवान्। तथा च स्वकार्यकाले 2012 वर्षपर्यन्तं टाटा समूहः 40 गुणितं यावत् उन्नतिं कृतवान्। टाटा समूहः न केवलं स्वस्य व्यापारस्य अन्तर्राष्ट्रीयकरणं कृतवान्, अपि तु व्यापारे विविधताम् अपि आनीतवान्। प्रातःकाले चायात् आरम्भं कृत्वा भोजने लवणं, लौहव्यापारात् हिरकापणपर्यन्तं वस्त्राणि, कारयानम्, अन्तर्जालः, दूरध्वनिः इत्यादिषु विविधेषु वाणिज्येषु रतन टाटा ग्राहकानां विश्वासं लब्धवान्। समाजस्य प्रत्येक स्तरस्य कृते टाटा आपणिकः रचयति स्म। JRD टाटा द्वारा उद्घाटितः एयर इंडिया अपि रतन टाटा पुनः सर्वकारतः क्रीतवान्। एकः वणिक् यस्य सम्पत्तिः 7,000 कोटितः अधिका अस्ति, सः एतावत् सरलं कथं भवितुं शक्नोति? एतत् ज्ञातुं नितिन गडकरी महोदयम् अपि शृणोतु इन्द्रदेव। शृण्मः। टाटा महोदयेन सह एकवारं गोष्ठी आसीत्। टाटा रतन महोदय मां दूरवाणी कृत्वा स्थानं पृष्टवान्। अहं कारचालकाय दूरवाणीं दातुं निर्देशितवान्। तदा अहं ज्ञातवान् रतन महोदय स्वस्य वाहनं स्वयमेव चालयति। तस्य स्यूतः अपि स्वहस्ते उत्थापयति। एतावत् धनम् आसीत्, किन्तु कदापि व्यक्तिगत विमानस्य प्रयोग न कृतवान्। यदा महोदयः अमेरिकादेशे आसीत् तदा विमानचालनस्य शिक्षणं प्राप्तवान्। एकवारं तु यदा विमानोपरि उड्डयति स्म, विमानस्य मुख्ययन्त्रं विफलं जातम्, किन्तु टाटा वर्यं निर्भीकः भूत्वा विमानं सुरक्षिततया आनीतवान्। इन्द्रदेव, अस्माकं दिव्यविमानस्य निरीक्षणं कृतम् अस्ति वा? विश्वकर्मा इत्यस्य कृतिः अस्ति पुष्पकविमानं। भवान् तस्य उपरि संशयं करोति वा? इन्द्रदेव, देवलोके वाणिज्यं किमर्थं नास्ति? अग्निदेव, वाणिज्यस्य कृते कौटिल्यशास्त्रं पठनम् आवश्यकम्। इन्द्रदेव, कौटिल्यमुनयः अर्थशास्त्रं देवलोकं प्रति अपि आनयतु। वाणिज्यमाध्यमेन मानवीयता, वाणिज्यमाध्यमेन सर्वलोकैकरणं, वाणिज्यमाध्यमेन नवीनीकरणं, वाणिज्यमाध्यमेन समाजसंरचना चेत् वायुदेव, वाणिज्यं तु पृथ्वीगृहे एव सम्भवः अस्ति। एतेषां कृते रतन टाटा वर्येण सदृशः एव मानवः आवश्यकः। अहं रतन टाटा वर्यस्य शीघ्रम् एव आनयामि। सः अस्मानं शिक्षणं कर्तुं शक्नोति। चित्रगुप्त, मां सूचयतु कदा गच्छामि। सः तु एकाकी एव अस्ति। तम् आनेतुं मम अपि कापि समस्या न भविष्यति। एकाकी कुत्र अस्ति? तस्य प्रिय शुनकः अस्ति। एकवारं तु रतन महोदय सर्वोच्च सम्मानं स्वीकर्तुं बकिंगम पैलेस अपि न गतवान्। किमर्थं न गतवान्? शृणोतु इन्द्रदेव। अहं मम शुनकं त्यक्त्वा
आङ्ग्लदेशं प्राप्तुं न इच्छामि। मम शुनकः स्वस्थः नास्ति, मम शुनकः मम परिवारः अस्ति। किन्तु टाटावर्येण विवाहं किमर्थं न कृतवान्? पश्यतु, सीमे गरिवाल् अपि एतत् एवं प्रश्नं तं पृष्टवती। दिने भवान् कार्यालये जनैः सह भवति, यदा गृहं प्राप्नोति तदा भवान् एकाकी न अनुभवति? अहं गृहे शान्तिः अनुभवामि। प्रत्येकदिनम् अहं चिन्तनमुक्तः शयनं करोमि, यत् भौतिकलाभानां कृते मया सिद्धान्तानां भेदनं न कृतम्। प्रातः गर्वम् अनुभवामि, तथा च केवलं टाटा इत्यस्य कृते न, किन्तु देशस्य कृते कार्यकरणार्थं नूतन ऊर्जा मम शरीरः प्रवहति स्म। विवाहः किमर्थं न कृतवान् रतन? विवाहस्य विषयं श्रुत्वा मम मस्तिष्कम् अमेरिकादेशं प्रति पलायनं करोति। कदाचित् सः समयः विवाहस्य कृते अनुचितः आसीत्। भवान् तु योग्यः अविवाहितः आसीत् रतन, तर्हि किमर्थम्? अहं कार्ये बहु संलग्नः आसम्, उचितं प्रयासं न कृतवान्, तथा च पर्याप्तं समयम् अपि विवाहस्य कृते न दत्तवान्। अहं मम कार्यं, टाटा समूहं, मम राष्ट्रं च मम हृदये सदा प्रधानतां दत्तवान्। रतन, अहं मन्ये यत् भवान् तु कोटिजनानां हृदयेषु अस्ति। इदानीम् अहं ज्ञातवान् यत् कथं मम गणितम् असन्तुलितं जातम्। किमर्थं चित्रगुप्त? रतन टाटा वर्यस्य शरीरं तु पञ्चभूते विलीनं भविष्यति, किन्तु सः आत्मानम् अपि वयम् आनेतुं समर्थाः न भविष्यामः। चित्रगुप्त, चित्रगुप्त, भवान् मम उपरि संशयः करोति वा? न महाराज, किन्तु रतन टाटा प्रत्येकं जनस्य हृदये अस्ति। भारतदेशं गौरवान्वितं कर्तुं रतन टाटा सर्वदा प्रयासं करिष्यति। चित्रगुप्त महोदयः सत्यमेव वदति। मानवस्य शरीर तु निश्चयेन पञ्चभूतेषु विलीनं भविष्यति, किन्तु तस्य विचाराः अस्माकम् आदर्शाः भूत्वा अस्माकं सदैव मार्गदर्शनं करिष्यन्ति। नमो नमः। अहं कुसुम जैन अहमदाबादतः। अहम् एतस्य नाटकस्य लेखनं कृतवती। अनुपमा भगिनी निर्देशिका महोदया, कृपया स्वपरिचयं ददातु। नमो नमः। अहम् अनुपमा भिण्डर् देहलीतः अस्मि। उषा भगिनी, कृपया स्वपरिचयं ददातु। नमो नमः। अहम् उषा गान्धी मुम्बईतः। अहं जया गद्रे मुम्बईतः अस्मि। अहं डॉक्टर प्रतिभा टाले गान्धीनगरे निवसामि। अहं कमल सिंह बघेल बुरहानपुर नगरतः। अहम् ओम प्रकाश चौरसिया बेगमगंजतः। अहं दीप्ति राजमोहन, अहं लंडन नगरे वसामि। मम नाम रूपाली अस्ति। अहं ठाणे नगरे निवसामि। नमो नमः। मम नाम सीए बॉस्के पारेख अस्ति। अहम् अहमदाबाद नगरे निवसामि। मम नाम हेमानी वाघेला अस्ति। अहम् अहमदाबाद नगरे निवसामि। अहम् अपर्णा गोखले अस्मि, पुणेतः निवासिति। अहं सुरेश गुप्ता अस्मि, थानानगर्यात्। धन्यवाद। डॉक्टर क्रांती खोळगे, पुणेतः अस्मि। करतालम्। धन्यवादः सर्वे, धन्यवादः। संचालक महोदय अग्रे कार्यक्रम चालयतु। उत्तमम् उत्तमं, शोभनं शोभनम्, आनन्ददायकः नाटकमासीत्।